हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् सभूमिम् विश्वतो बृहत्पा अद्यतिष्ठद्दशाङ्गुलम् पुरुषयेवेदगुम् सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषारः यदन्नेनातिरोहति एतावानस्य महिमा पुनः ततो विश्वं व्यक्रामत् शासनानसने अपि तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयेत्म शरद्धविः सप्तास्यासन् परितयः त्रिसप्तशमिदकृताः देवायद्यज्ञम् तन्वानाः अवत्नन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यारिषयश्च ये तस्माद्यज्ञात् सर्वभूतः संवृतम् बृहदाज्यम् पशुगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः त्रिदशामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एकेजो भयादतः गावोह जज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषम् यदतुः कथिताव्यकल्पयन् मुखम् किमस्य कौ बाहु कावोरुपादावुच्येत ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वदस्य यद्वैष्यः पद्यागुम् शूद्र अजायत चन्द्रमा मनसो जातः चक्षो सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् समवर्तत अध्याम् भूमिर्दिशस्रोत्रात् तदा लोकागुम्मकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः
नामानि कृत्वा विवदन्यदास्ते दादा पुरस्ताद्यमुदाजहार चक्र प्रविद्वान् प्रतिशश्च तस्रः तमेवं विद्वान् अमृत इह भवति नान्यपन्ता अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्य सम्भूतपृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य स्पष्टापि तदद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णन्तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यपन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेदसः यो देवेभ्य आदपदि यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ऋचम् ब्राह्मम् जनयन्तः देवाग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे श्रीष्यते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण ॐ